यस्य स्मरणमात्रेण जन्मसंसारबन्धना विमुच्यते नमस्तस्मै विष्णवे प्रभ विष्णवे नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभ विष्णवे वैशम्पायनुवाच श्रुत्वा धर्मा न शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाव्यभाषत युधिष्ठिर उवाच किमेकम् दैवतम् लोके किम् वाप्येकम् परायणम् स्तुवन्तः कम् कमर्चन्तः प्राप्नुयुर्मान शुभम् को धर्मः सर्वधर्माणाम् भवतः परमो मतः कि मुच्यते मुच्य जन्म संसार